स्वागतमत्र भवतां सर्वेषां संस्कृतविद्यार्थिनाम् अध्येतॄणाञ्च बन्धव प्रथमकालांशे एष एषा एतत् सः सा तत् कः का किम् इति अव्ययशब्दानां सर्वणां शब्दानां लिङ्गानुसार अस्माभिः अभ्यासः कृतः। अस्मिन् द्वितीये कालांशे विभिन्न अव्ययशब्दाः सन्ति। अत्र तत्र सर्वत्र कुत्र अन्यत्र एकत्र इति शब्दानाम् अभ्यासः वयं कुर्मः। अहं कथयामि यत् भारतस्य प्रतिष्ठा द्वे संस्कृतं संस्कृतिस्तथा। यथा संस्कृतभाषा भारतस्य आत्मा अस्ति तथैव श्लोक संस्कृतस्य आत्मा अस्ति। सम्प्रति तु संस्कृतसम्भाषणस्य सरलन्यूनतम निर्धारितपाठ्यक्रमः चलति, परन्तु संस्कृतसम्भाषणानन्तरम् अहं श्लोकगानपरम्परा छन्दोज्ञानं नीत्वा अहम् उपस्थास्यामि। विविध छन्द परंपरा भारतस्य सांगीतिक महान परंपरा अस्ति। अतः लयबद्ध आरोह अवरोह यतिगतिपूर्वक कथं संस्कृतश्लोकगानं भवति अहं विश्वासपूर्वकं कथयामि यत् विधिपूर्वकं सम्भाषणानन्तरम् अस्य अभ्यासः अपि कारयिष्यामि। चलामः अग्रे। संस्कृतसम्भाषणस्य द्वितीयकालांशः। अस्मिन् कालांशे चित्रं दृष्ट्वा सर्वे वदन्तु। प्रथमचित्रमस्ति सस्यम् अत्र अस्ति। एतत् उदाहरणमस्ति। सस्यम् अत्र अस्ति। सस्यमिति सस्यं टपोधा पादप। सस्यम् अत्र अस्ति। वृक्षः तत्र अस्ति। अत्र अस्ति तत्र अस्ति। जो पास में है उसके लिए अत्र, दूर है उसके लिए तत्र। सस्यम् अत्र, वृक्षः तत्र अस्ति। सम्यक्। एतत् उदाहरणं दृष्ट्वा द्वितीयं चित्रम् अहं कारयानम् अस्ति। अहं पृच्छामि यत् कारयानं कुत्र अस्ति? कारयानम् अत्र अस्ति। अतः रिक्तस्थानं पूरयतु। प्रथमं वदतु, पुनः लिखतु। भवान् देवालयः तत्र अस्ति। चित्रे दृश्यते न वा? चित्रे देवालयः न दृश्यते, दूरी वर्तते। अतः देवालयः तत्र अस्ति। सम्यक्। देवालयः कुत्र अस्ति? देवालयः तत्र अस्ति। एवम् अत्र तत्र कुत्र यत्र एते अव्ययशब्दाः विभिन्नेषु वाक्येषु आगच्छन्ति। प्रायः संस्कृतसम्भाषणे येषाम् अभ्यासः अपि आवश्यकमस्ति। अत्र दृश्यते कोष्टक आवरणं। सर्वत्र अन्यत्र। सर्वत्र अस्य अव्ययस्य प्रयोगः कुर्मः वयं। उदाहरणं दृष्ट्वा वदतु। प्रथमं वाक्यं वायुः सर्वत्र अस्ति। वायुः कुत्र अस्ति? सर्वत्र। वायुः सर्वत्र अस्ति। देवः सर्वत्र अस्ति। देवः अपि सर्वत्र अस्ति। पुनः द्वितीय अव्यय मम मित्रम् अन्यत्र अस्ति। मित्रं सम्यक्। मित्र इति न भवति। मित्रशब्द नपुंसकलिङ्ग प्रायः। मित्रे मित्राणि। एवं मम मित्रम् अन्यत्र अस्ति। अत्र नास्ति, अन्यत्र अस्ति। मम मित्रम् अन्यत्र अस्ति। तस्य गृहम् अन्यत्र अस्ति।
तस्य गृहम् अन्यत्र अस्ति। एवं सर्वत्र अन्यत्र प्रयोगमाध्यमेन वयम् अभ्यासं कुर्मः। 12 उदाहरणानि वयम् अभ्यासं कुर्मः। प्रथमं तावत् पुस्तकम् अत्र अस्ति। 12 वाक्यानि रचयन्तु भवन्तः सर्वे। आवरणं दृष्ट्वा कोष्टके पुस्तकं गृहम् अत्र तत्र कुत्र सर्वत्र अन्यत्र एकत्र अस्ति नास्ति इति येषां शब्दानां प्रयोगं कृत्वा 12 वाक्यानि रचयन्तु। प्रथमं किं? पुस्तकम् अत्र अस्ति, पुस्तकं तत्र अस्ति, पुस्तकं कुत्र अस्ति? पुस्तकं सर्वत्र अस्ति। मम पुस्तकम् अन्यत्र अस्ति, पुस्तकम् एकत्र अस्ति। एवं गृहम् अत्र अस्ति, गृहं तत्र अस्ति, गृहं कुत्र अस्ति? गृहं सर्वत्र अस्ति, गृहम् अन्यत्र अस्ति, गृहम् एकत्र अस्ति। अस्ति नास्ति कस्यापि शब्दस्य प्रयोगः करणीयः। एतस्य कोष्टकस्य आधारेण वाक्यानि लिखन्तु स्वपुस्तिकामध्ये। एतत्तु गृहकार्यमस्ति। सम्यक् गृहकार्यं। संस्कृतभाषायाः अभ्यासः प्रथम उच्चारणमाध्यमेन, द्वितीय लेखनमाध्यमेन। एवं धाराप्रवाहः संस्कृत आगमिष्यति, चलिष्यति। अतः लेखनपूर्व उच्चारणाभ्यासः आवश्यकमस्ति। 12 वाक्यानि अत्र तत्र सर्वत्र कुत्र कोऽपि कर्तुं शक्यते। पुनः चित्रं दृष्ट्वा कक्षामध्ये छात्रछात्राः तिष्ठन्ति। अत्र प्रथमचित्रे कः अपि छात्रः वदति, चित्रं पश्यतु भवान्। अहं जनार्दनः, छात्रः कथयति अहं जनार्दनः। अहं कोऽपि परिचयं ददाति तर्हि कथयति अहं, यथा अहं राजेशजोशी, तथा भवान् अपि कथयतु अहं सुरेशः, गणेशः, महेशः, नीलेशः। एवं तर्हि जनार्दनः कथं कथयति? अहं जनार्दनः। अहं लता, भवान् कः? शिक्षिका पृच्छति अहं लता, भवान् कः? तर्हि जनार्दनः कथयति अहं जनार्दनः। सम्यक्। एवं पुनः शिक्षिका कामपि छात्रां लक्ष्यीकृत्य कथयति। प्रथमं छात्रां लक्ष्यीकृत्य, द्वितीयचित्रे छात्रां लक्ष्यीकृत्य कथयति अहं लता, भवती का? भवती का? तर्हि छात्रा कथयति अहं निर्मला, अहं माया, अहं जीवा, अहं ऋचा, अहं केनिका। एवं किमपि शक्तुम्, अहं लावण्या, एवं कापि नाम। सम्यक्। परिचय संस्कृतवार्तालापस्य प्रमुखाधारः परिचयः प्रथमः। अतः पुल्लिङ्गशब्दकृते भवान्, स्त्रीलिङ्गशब्दकृते भवती। भवान् कः? प्रथमवाक्ये भवति, प्रथमं वाक्यं भवान् कः? सर्वप्रथमं स्वस्य परिचयः। अहं वैद्यः। कोऽपि चिकित्सकः अस्ति, कथयति यत् अहं वैद्यः। भवान् कः? वैद्यः विद्यार्थिनं किं कथयति? अहं वैद्यः। भवान् कः? तर्हि विद्यार्थी कथयति अहं विद्यार्थी। सम्यक्। एवं स्वपरिचयं ददातु। द्वितीयचित्रमस्ति अत्र भवान् शब्दस्य प्रयोगः जातः।
इदानीं भवति। प्रथमचित्रे स्त्री कथयति अहं गृहिणी, अहं गृहिणी। भवती का? प्रथमकालांशे भवान् भवति इति अनयोः शब्दयोः अभ्यासः जातः, परन्तु द्वितीयकालांशे प्रत्यास्मरणमस्ति। प्रत्यास्मरणं पुनः भवती का? तर्हि छात्रा कथयति अहं विद्यार्थिनी। किम्? अहं विद्यार्थिनी। इदानीं भवन्तः सर्वे लिखन्तु, एतस्य उत्तरं लिखतु। भवान् कः? प्रश्नः अस्ति भवान् कः? भवान् कः इति अस्य प्रश्नस्य उत्तरः अहं विद्यार्थी। चित्रं दृष्ट्वा, प्रथमचित्रं दृष्ट्वा, द्वितीयचित्रं दृष्ट्वा लिखतु भवती का? तर्हि उत्तरं किं भविष्यति? अहं विद्यार्थिनी। तर्हि अस्मिन् चित्रे, अस्मिन् प्रकोष्ठे आवरणे अहं, भवान्, भवती इत्येषां शब्दानां प्रयोगः प्रायः सम्भाषणे भवति एव। अग्रे चलामः। उदाहरणं दृष्ट्वा तादृशवाक्यानि लिखतु। उदाहरणं दृष्ट्वा अस्मिन् कोष्टके एतस्य तस्य षष्ठीविभक्तिप्रयोगः कुर्मः वयं। सम्यक्। सर्वप्रथमं किं जातः? सः, एषः, सः, यः, वः, एषा, सा, का, कः, का, किम्, एषः, एषा, एतत्, सः, सा, तत्। अस्मिन् द्वितीयकालांशे षष्ठीप्रयोगः आधारभूतः। अस्य प्रथमप्रकोष्ठे पश्यतु, कोऽपि देवस्य चित्रम् अस्ति, रामः लिखितमस्ति अत्र, रामः। तर्हि मध्ये एका छात्रा अस्ति, वामपार्श्वे रामस्य चित्रं दृष्ट्वा सा कथयति एतस्य नाम रामः। एतस्य नाम किं? रामः। किं नाम? रामः। तस्य नाम कृष्णः। तस्य किं नाम? कृष्णः। एतस्य तस्य। सम्यक्। तर्हि अस्मिन् प्रकोष्ठे आवरणे चित्रे एतस्य तस्य, इसका उसका, अनयोः शब्दयोः अभ्यासः कुर्मः वयं। प्रथमावरणम्। एतस्य नाम रामः, तस्य नाम कृष्णः। उदाहरणं भवान् वदतु। मैंने आपके लिए छोड़ दिया था, आप बोले मेरे साथ। एतस्य नाम रामः। नाम शब्द नपुंसकलिंग प्रायः, अतः नामः न, नाम। एतस्य नाम गणेशः। एतस्य नाम गणेशः। देखो पुल्लिंग शब्दस्य अन्ते विसर्गस्य उच्चारणं ह प्रायः, ह गणेशः। अतः ह माध्यमेन कपालभाति क्रिया भवति। संस्कृतभाषा पूर्णा वैज्ञानिका भाषा अस्ति। अनुस्वारमाध्यमेन भ्रामरी अभ्यासः भवति। कथं? रामं भजे, रामं रमेशं भजे, रामः राजमणिसदः विजयते, रामः राजमणिः। विसर्गमाध्यमेन कपालभातिप्रयोगः, अनुस्वारमाध्यमेन कस्य प्रयोगः? भ्रामरी प्रयोगः। अतः संस्कृत उच्चारणेन योगक्रिया अपि भवति। एतस्य नाम राम, तस्य नाम आञ्जनेय। तस्य किं नाम? आञ्जनेय, अञ्जनिपुत्र। अञ्जनी शब्दः भवति। अञ्जनी शब्दे ढक् प्रत्यय माध्यमेन आञ्जनेय भवति। यथा विनता वैनतेयः, कुन्ती कौन्तेयः, राधा राधेय, माद्री माद्रेय, तथा अञ्जनी आञ्जनेयः। एवं तस्य नाम किं? तस्य नाम आञ्जनेय, उसका नाम आञ्जनेय है।
तृतीयचित्रम् एतस्य नाम किं? लिखन्तु सर्वे प्रकोष्ठे, रिक्तस्थलं पूरयतु। तृतीयवाक्यम् एतस्य नाम शिवः, तस्य नाम राघवेन्द्रः। सम्यक्। एवं प्रथमं वदतु, पुनः लिखतु। अग्रे चलामः। एतस्य नाम रामायणम्। एतस्य नाम किं? रामायणम्। एतस्य नाम रामायणम्। तस्य नाम महाभारतम्। रामायणं महाभारतं नपुंसकलिङ्ग शब्द। रामायणं महाभारतं काव्यमस्ति न, अतः नपुंसकलिङ्ग शब्द। परन्तु नपुंसकलिङ्ग प्रायः प्रथमा द्वितीयानन्तरं पुल्लिङ्गवत् चलति। एतस्य नाम किं? रामायणम्। एतस्य नाम रामायणं, तस्य नाम महाभारतं। सम्यक्। अग्रे चलामः। इदानीं स्त्रीलिङ्गशब्दाः सन्ति। स्त्रीलिङ्गशब्दाः। एतस्याः नाम लक्ष्मीः। यदि पुल्लिङ्ग भवति तर्हि एतस्य नाम रामः। यदि स्त्रीलिङ्ग भवति तर्हि एतस्याः किम्? एतस्याः। एतस्याः नाम लक्ष्मीः। सम्यक्। तस्याः नाम सरस्वती। लक्ष्मीः सरस्वती। कुत्र विसर्ग आयाति, कुत्र न आयाति, न आगच्छति इति ध्यानं करणीयम्। एतस्याः नाम लक्ष्मी, तस्याः नाम सरस्वती। उदाहरणं दृष्ट्वा रिक्तस्थलं पूरयतु। भवन्तः सर्वे पूरयन्तु। द्वितीयवाक्यम् एतस्याः नाम किम्? उमा। उमा। एतस्याः नाम उमा, तस्याः नाम गीता। वदन्तु सर्वे। तस्याः नाम गीता। पुनः तृतीयवाक्यं रचयतु। एतस्याः नाम लीला। एतस्याः किं नाम? एतस्याः नाम लीला, तस्याः नाम रमा। सम्यक्। पुनः एतस्याः नाम गायत्री। एतस्याः किं नाम? एतस्याः नाम तस्याः नाम भारती। एवम् एतस्याः नाम गायत्री, तस्याः नाम भारती। अग्रे चलामः। आवरणे विद्यमानस्य पदस्य उचितरूपं लिखन्तु सर्वे। रिक्तस्थले लिखन्तु। उदाहरणं प्रथमवाक्यम् उदाहरणरूपे अस्ति। आवरणे प्रकोष्ठे अस्ति सरयूनदी। तर्हि सरयूनदी शब्दे षष्ठीविभक्ति काकेकी प्रयोगं कुर्मः वयं। सम्यक्। यथा वाक्यम् अस्ति सरयूनद्याः तीरे अयोध्या अस्ति। यदि वयम् अभ्यासं कुर्मः चेत् तर्हि अयोध्या कस्याः तीरे अस्ति? अयोध्या नगरी कस्याः तीरे? सरयूनद्याः। मूलशब्द अस्ति सरयूनदी, षष्ठीविभक्ति प्रयोग सरयूनद्याः। नद्यः नद्यो नदीनां नद्याम् अपि भवति। सरयूनद्याः तीरे अयोध्या अस्ति। अतः आवरणे प्रकोष्ठे षष्ठीप्रयोगः, षष्ठीविभक्तिप्रयोगः। रचयतु, लिखन्तु सर्वे। अयोध्या। अहं पृच्छामि, भवान् प्रथमं वदतु, पुनः लिखतु। दशरथः कस्यः राजा? दशरथः कस्यः राजा? अयोध्याः राजा दशरथः। वाक्यम् एवं पूर्ण भविष्यति। अयोध्यायाः राजा दशरथः। पुनः द्वितीयवाक्यम् कस्य चत्वारः पुत्राः? पुनः शृण्वन्तु सर्वे। कस्य चत्वारः पुत्राः? दशरथस्य चत्वारः पुत्राः। एवं दशरथ शब्दस्य षष्ठी विभक्ति। दशरथस्य
चत्वार पुत्रः। प्रथमः नाम रामः। प्रथमस्य नाम रामः। कस्य नाम राम? प्रथमस्य नाम रामः। वदन्तु लिखन्तु च। पहले लिखें कोष्टक, पहले बोलें और फिर लिखें अपनी डायरी में, अपनी पुस्तिका में। तो लिखने और बोलने का अभ्यास कीजिए। यदि मैं जल्दी चल रहा हूँ तो आप वीडियो को रोक सकते हैं अपने काम को करने के लिए। वीडियो को पॉज करके रोक लें और फिर करें। इस तरह से ये अभ्यास शनै कंथा शनै पंथा शनै पर्वत लंघनम, धीरे धीरे रे मना धीरे सब कुछ हो। अभ्यास है। इस अभ्यास के बिना हम संस्कृत के उस महान ज्ञान को जान नहीं पाएंगे। आइए सरल माध्यम से अभ्यास करते हुए आगे बढ़ें। प्रथमस्य नाम रामः, द्वितीय नाम भरतः। एषा तु त्रुटिपूर्णवाक्यं, त्रुटिपूर्णं वाक्यमस्ति। सम्यक् कथं भविष्यति? प्रथमस्य नाम रामः, द्वितीयस्य नाम भरतः। कस्य नाम भरतः? दशरथस्य द्वितीयस्य पुत्रस्य नाम भरतः। द्वितीयस्य नाम भरतः, तृतीयस्य नाम लक्ष्मणः, चतुर्थस्य च नाम शत्रुघ्नः। एवं प्रथमस्य नाम राम, द्वितीयस्य नाम भरतः, तृतीयस्य नाम लक्ष्मणः, चतुर्थस्य च शत्रुघ्नः। एवं पुनः अग्रे चलामः। पुल्लिंग शब्दान्ते स्य मूल सुप्रत्ययः। संस्कृत व्याकरणे, पाणिनि व्याकरणे, लघुसिद्धांत कौमुद्यम प्रायः सुऔजस् अमोक्षष्टाभ्यां भी, परंतु अत्र सरलीकृत प्रायः रूपः अस्ति। तर्हि चलामः अग्रे। वयं रामः कस्यः पुत्रः? यदि पुल्लिंग शब्दः अस्ति तर्हि दशरथस्य, परन्तु अत्र मातुनाम। तर्हि एतत् पूर्वं वयम् अभ्यासं कुर्मः यत् तस्यः, एतस्यः। एवम् अग्रे चलामः। रामः कस्यः पुत्रः? वदन्तु सर्वे। रामः कौसल्यायाः। कस्यः? कौसल्यायाः पुत्रः अस्ति इति शब्दस्य प्रयोगः प्रायः न करणीयः। चलति, कोई जरूर नहीं अस्ति भवती लगाना बार बार। रामः कस्यः पुत्रः? कौसल्यायाः पुत्रः। भरतः कैकेय्याः पुत्रः। कैकेय्याः। पुनः अग्रे चलामः। लक्ष्मणः आवरणके अस्ति, अतः लक्ष्मणशब्दे षष्ठी प्रयोग कथं भविष्यति? लक्ष्मणस्य माता सुमित्रा, शत्रुघ्नस्य च माता सुमित्रा। एवं कस्य माता सुमित्रा? लक्ष्मणस्य माता सुमित्रा। कस्य माता सुमित्रा? शत्रुघ्नस्य च माता सुमित्रा। एवं रामः रावण च वधं कृतवान्। एतत् वाक्यमस्ति, परन्तु आवरणके रावणः शब्दे षष्ठी विभक्ति कृत्वा, तर्हि पुल्लिंग शब्दः अस्ति न, तर्हि किं भविष्यति? रामः रावणस्य वधं कृतवान्। पुनः कुम्भकर्णस्य च वधं कृतवान्। रामः रावणस्य कुम्भकर्णस्य च वधं कृतवान्। एवं पुनः अग्रे चलामः। अभ्यासः कुर्मः। षष्ठी विभक्ति। संस्कृतसम्भाषणे प्रायः एतस्यः, तस्यः, एतस्य, तस्य इति शब्दानां प्रयोगः सम्भाषणे प्रायः भवत्येव। अस्मिन् द्वितीयकालांशे षष्ठी विभक्ति अभ्यासः महत्वपूर्णः अस्ति। मथुरा राजा अग्रसेन। अहं पृच्छामि,
अग्रसेनः कस्यः राजा? अग्रसेनः कस्यः राजा? वदन्तु सर्वे। मथुरायाः राजा अग्रसेनः। सम्यक्। एवं। कंसः कस्य पुत्रः? कंसः भगवान् कृष्णस्य मातुलः आसीत् न, कंसः। कंसः कस्य पुत्रः? उग्रसेनस्य। एवम्, उग्रसेनस्य पुत्रः कंसः। पुनः अग्रे चलामः। तृतीयवाक्यं। कस्य भगिनी देवकी? कस्य भगिनी? यस्य। यदि पुल्लिंग भवति तर्हि यस्य, कंसस्य। अतः कस्य? कंसस्य। कंसस्य भगिनी देवकी। भगवान् कृष्णस्य माता देवकी कस्य भगिनी आसीत्? कंसस्य भगिनी देवकी। पुनः अग्रे चलामः। चतुर्थवाक्यं। देवकी पतिः वसुदेवः पुत्रः कृष्णः। तर्हि देवकी शब्दे षष्ठीविभक्ति प्रयोग कुर्मः वयं। देवक्यायाः पतिः वसुदेवः, पुत्रः कृष्णः। देवकी के पति वसुदेव थे और पुत्र कृष्ण थे। एवं अग्रे चलामः। पंचम वाक्य। कृष्णः नन्दगोपस्य। कृष्णः नन्दगोपस्य यशोदायाः च पालितपुत्रः। नंद बाबा के और यशोदा के पालित पुत्र थे। कृष्णः कस्य कस्याः च पालित पुत्रः? नंदगोपस्य यशोदायाः च। दोनों में षष्ठी लगा दी हमने, एक पुल्लिंग दूसरा स्त्रीलिंग। देखिए कुंती में षष्ठी विभक्ति लगाते हैं। आइए। अर्जुन कस्य पुत्रः? कस्यः पुत्रः? अर्जुनः अस्मिन् वाक्ये पुत्रः अर्जुनः। तर्हि अर्जुनः कस्याः पुत्रः? कुन्त्यायाः। सः अर्जुनः कृष्ण भगिनी सुभद्रा। येषु शब्देषु तत् षष्ठी विभक्ति आगमिष्यति। सः अर्जुनः कृष्णस्य भगिन्यायाः सुभद्रायाः पति। सः अर्जुनः कृष्णस्य भगिन्यायाः सुभद्रायाः पति। कृष्ण की बहन कौन? सुभद्रा। कृष्ण की बहन सुभद्रा के पति थे यहाँ नहीं है। सुभद्रा में षष्ठी लगाएंगे। सुभद्रा पुत्र अभिमन्यु। कस्याः पुत्र अभिमन्यु? सुभद्रायाः पुत्रः अभिमन्यु। अभिमन्यु पतिः कस्याः पति? उत्तरायाः पति। कस्याः? उत्तरायाः। उत्तरा नाम आसीत्, अभिमन्युः पत्नी आसीत् उत्तरा। अतः अभिमन्यु कस्याः पति? उत्तरायाः पति। अब पुनः उत्तरा विराटराजः अत्र शब्दः अस्ति। उत्तरा कस्य पुत्री? विराटराज्ञः। राजशब्द राजा राजानो राजन षष्ठी विभक्ति राज्ञः एवं भवति। उत्तरा विराटराज्ञः पुत्री, विराट राजा की पुत्री थी उत्तरा। एवं अत्र पुनः अग्रे चलामः वयं। चित्रं दृष्ट्वा वाक्यानि रचयन्तु सर्वे। स सा। सम्यक्। सः सा। प्रथमचित्रे सा गच्छति, सा गच्छति, सः आगच्छति। तृतीयवाक्यं सः पठति,
चतुर्थवाक्यं सः लिखति, पंचमवाक्यं सः क्रीडति, षष्ठवाक्यं सः पीबति, सप्तमवाक्यं सः खादति, अष्ट सा पश्यति, नवम वाक्य सः हसति, दसवें वाक्यं देखें सः आनयति, टंकण दोषः, नयति आनयति, ला रहा है, नयति ले जाता है, ले जा रहा है तो नयति, ला रहा है तो आनयति, सः आनयति। एवं ठीक है, सहसा दश वाक्यानि सन्ति अत्र अस्मिन् प्रकोष्ठे आवरणे, दश क्रियाशब्दाः सन्ति। गच्छति, आगच्छति, पठति, लिखति, क्रीडति, पिबति, खादति, पश्यति, हसति, नयति, आनयति वा। सम्यक्? येषां क्रियाशब्दानाम् अभ्यासः कुर्मः। केन माध्यमेन? एष एषा, सः सा, भवान् भवति, एतैः शब्दैः सह रचयतु तावत्। एषः गच्छति, सम्यक् अस्ति? न, त्रुटिपूर्णं वाक्यम्। एषा गच्छति, एषा आगच्छति द्वितीयवाक्ये? न न न, एषः आगच्छति। तृतीयवाक्ये किम् एषा पठति? न न न, एषः पठति। एवं सः आगच्छति, सः नयति, सा आगच्छति, सा पठति, एवं विविधवाक्यानि रचयन्तु। भवान् आगच्छति, भवती लिखति, भवती पश्यति, भवती हंसती, आप हंस रही हैं, आप हंसती हैं, भवती पीबती, आप पी रही हैं। एवं यहाँ पर संभाषण का ये एक छोटा सा पाठ्यक्रम निर्धारित किया गया है, बनाया गया है। यहाँ त्वम युवाम यूयम की जो हमारी मध्यम पुरुष की रचना है संस्कृत व्याकरण में, उसको थोड़ा सा पृथक रखा गया है। सहज और सरल तरीके से संस्कृत छात्रों को अभ्यास, संभाषण का अभ्यास कराने के उद्देश्य से एक नई विधा संस्कृत संभाषण की। ध्यान दें आप, भवान और भवती कहते भी तो हैं, तू या तुम से आप कहना श्रेष्ठ है। यदि हम संस्कृत में आप कहेंगे तो भवान भवती कहेंगे, पुरुष होगा तो भवान, स्त्री है तो भवती। अगर भवान है तो प्रथम पुरुष ही हो जाएगा। भवान गच्छति, भवान आगच्छति, भवान पठति, भवान लिखति, भवान क्रीडति, भवान हसति पिबति, भवान पश्यति, भवान हसति, भवान आनयति। एवं भवती, भवती गच्छति, आप जा रही हैं, भवती आगच्छति, आप आ रही हैं, भवती पठति, आप पढ़ रही हैं, भवती लिखति, आप लिख रही हैं, भवती क्रीडति, आप खेल रही हैं, भवती पीबति, भवती खादति, भवती पश्यति, भवती हसति, भवती नयति, आप ला रही हैं। एवं केवल सः सा शब्द माध्यमेन वाक्य रचना नैव भविष्यति। सः सा एषः एषा भवान् भवती एतैः शब्दैः सह क्रियापदानाम् अभ्यासम् आवश्यकमस्ति। पुनः अग्रे चलामः। अहम्, अहमिति शब्दस्य प्रयोगः कुर्मः वयं। कापि स्त्री कथयति अहं गच्छामि, अहं गच्छामि, तर्हि उदाहरणं दृष्ट्वा उपरितनक्रियापदानि परिवर्तयतु। अभी जो ऊपर दिखाए थे उसको हमें उसमें बदलना है। एषा स्त्री कथयति यत् अहं गच्छामि। अब हम इस पूरे 10 वाक्यों में, 9 वाक्यों में अहम अहम के वाक्य बनाएंगे, इनको देख करके। सम्यक? अहम गच्छामि, अहम आगच्छामि, अहम पठामि, अहम लिखामि, अहम क्रीडामि, अहम पिबामि, अहम खादामि, अहम पश्यामि, अहम हसामि, अहम नयामि। एवं
अहम मैं आ रहा हूँ, जा रहा हूँ, खेल रहा हूँ, कूद रहा हूँ, पढ़ रहा हूँ, लिख रहा हूँ। इस प्रकार ये यहाँ अभी आपको इनका अभ्यास कराया, आगे ये धारा जारी रहेगी। आप प्रतिदिन इसका अभ्यास करें 1 सप्ताह पर्यंत। ये छोटा सा पाठ्यक्रम है अपने आप में, इस पर कोई तर्क वितर्क कुतर्क न करके यदि हम संस्कृत सीखना चाहते हैं, बोलना चाहते हैं, लिखना चाहते हैं तो इस छोटे से पाठ्यक्रम को अंगीकृत कीजिए, आत्मसात कीजिए। धीरे धीरे ज़रूर अवश्य ही आपकी लिखित और मौखिक अभिव्यक्ति अविरल प्रवाह चल पड़ेगा, ऐसा मेरा विश्वास है। संस्कृत की परंपरा, व्याकरण परंपरा थोड़ी सी आगे जाकर के स्तरीय होगी, किंतु प्रवेश के लिए कि किसी भी कार्य के लिए प्रवेश ही तो कठिन है। यदि हम प्रवेश करते हैं तो वह कार्य सरल हो जाता है। तो सभी विद्यार्थी जो रुचिपूर्वक मेरे वीडियो को देख रहे हैं उन सबको मैं साधुवाद देता हूँ, धन्यवाद देता हूँ। और एक बार पुनः कहना चाहता हूँ कि जिन्होंने चैनल को सब्सक्राइब नहीं किया है वे चैनल को सब्सक्राइब ज़रूर करें, इस वीडियो को लाइक करें, कमेंट करें, ताकि आपकी जो समस्याएं हैं वो मैं बोल सकूँ। आप लिखें, हिंदी में लिखें, अंग्रेजी में लिखें, कोई बात नहीं। धीरे धीरे शनि शनि अभ्यास होगा, मैं फिर आपको धीरे धीरे कमेंट्स में संस्कृत में कैसे लिखेंगे, हिंदी में कैसे लिखेंगे ये बताऊँगा। आप इस चैनल को, मेरे YouTube चैनल को ज़रूर सब्सक्राइब करें। जिन्होंने सब्सक्राइब कर रखा है वो बने रहें, लेकिन जिन्होंने नहीं किया है वो सब्सक्राइब करें और नोटिफिकेशन के लिए बेल पर ऑल की जो नोटिफिकेशन है उसको टच करके स्वीकार करें। तो ये हमारा संस्कृत, मेरा पढ़ाने का उद्देश्य संस्कृत ज्ञान है। इस महान परंपरा को हम धीरे से किस प्रकार सरल तरीके से आगे जाएंगे, क्योंकि श्लोक संस्कृत की आत्मा है। उस श्लोक ज्ञान को, श्लोक ज्ञान को और श्लोक गान को, दोनों को मैं आपको YouTube वीडियो के माध्यम से इस क्रूर कोरोना काल में मैं आपको घर बैठे उपलब्ध कराऊंगा। और आप, यदि आप में श्रद्धा है तो आप निश्चित ही उसको पा करके, सीख करके, पढ़ करके प्रसन्नता का अनुभव करेंगे। धन्यवाद। जय तो भारतम, जय तो संस्कृतम।